कालीन श्री स्वामी ओंकारानंदाय नमः। Today let us learn Bhagavad Gita chapter 18 Moksha Sannyasa Yoga shloka numbers 76 to 78. Repeat after me. राजन् संस्मृत्य संस्मृत्य राजन् संस्मृत्य संस्मृत्य राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् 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 केशवार्जुनयोः पुण्यम् केशवार्जुनयोः पुण्यम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः हृष्यामि च मुहुर्मुहुः हृष्यामि च मुहुर्मुहुः. Let us chant together. राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः. Now you chant. राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः. Listen to me. राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः. Repeat after me. Shloka number 77. तच्च संस्मृत्य संस्मृत्य तच्च संस्मृत्य संस्मृत्य तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरे रूपमत्यद्भुतं हरे रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् विस्मयो मे महान् राजन् विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः हृष्यामि च पुनः पुनः हृष्यामि च पुनः पुनः. Let us chant together. तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः. Now you chant. तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः. Listen to me. तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः. Repeat after me. Shloka number 78, last shloka of the day. यत्र योगेश्वरः कृष्णो यत्र योगेश्वरः कृष्णो यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः तत्र श्रीर्विजयो भूतिः तत्र श्रीर्विजयो भूतिः. ध्रुवानीतिर्मतिर्मम ध्रुवानीतिर्मतिर्मम ध्रुवानीतिर्मतिर्मम. Let us chant together. यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम. Now you chant. यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः
तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम. Listen to me. Yatra Yogeshwara Krishno Yatra Partho Dhanurdharaha Tatra Shri Vijayo Bhutihi Dhruvani Tirmatirmama. Now listen to all the three shlokas of the day. Rajan Samsmrutya Samsmrutya संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवा नीतिर्मतिर्मम. ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः. Sanjaya said, O king, remembering again and again this wonderful and sacred dialogue between Krishna and Arjuna, I rejoice again and again. And remembering again and again that wonderful form of Krishna, great is my amazement. O king, I rejoice again and again. Where Krishna, the Lord of Yoga, where Arjuna, the wielder of the bow, there will always be prosperity, victory, welfare, and well-being. This is my conviction. संजय बोले, हे राजन, भगवान श्री कृष्ण और अर्जुन के इस पवित्र और अद्भुत संवाद को याद कर करके मैं बार बार हर्षित हो रहा हूँ. हे राजन, भगवान श्री कृष्ण के उस अत्यंत अद्भुत विराट रूप को भी याद कर करके मुझे बड़ा भारी आश्चर्य हो रहा है और मैं बार बार हर्षित हो रहा हूँ. जहाँ योगेश्वर भगवान श्री कृष्ण हैं और जहाँ गांडीव धनुषधारी अर्जुन हैं, वहाँ ही श्री विजय विभूति और अचल नीति है, ऐसा मेरा मत है.